श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि प्रपद्येदं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारश्रवन्त्येव यन्मूर्त्या शर्करायितम् प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारश्रवन्त्येव यन्मूर्त्या शर्करायितम् विगाहे तीर्थबहुलां शीतलां गुरुसन्ततिम् श्रीनिवासदयाम्बोधिपरीवाह परम्पराम् कृतिनः कमलावासकारुण्यैकान्तिनो भजे धत्ते यत्सोक्तिरूपेण त्रिवेदे सर्वयोग्यताम् पराशरमुखान् वन्दे भगीरथनये स्थितान् कमलाकान्तकारुण्यगङ्गाप्लावितमद्भितान् अशेषविघ्नशमनमनेकेश्वरमाश्रये श्रीमतः करुणाम्बोधौ शिक्षाश्रोतैवात्थितम् समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीम् श्रेयसीं श्रीनिवासस्य करुणामिवरोपिणीम् वन्दे वृषगिरीशस्य महिषीं विश्वधारिणीम् तत्कृपा प्रतिघातानां क्षमया वारणं जया निशामयतु नाम नीलायद्भोगपटलैर्ध्रुवम् भावितं श्रीनिवासस्य भक्तदोषेष्वदर्शनम्